ओम श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः। ओम अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागश्च हृषीकेशः पृथक् केश निषोदनासि भगवान् उवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणा त्याज्यम दोषवदत्ते के कर्म प्राहुर्मनीषणा यज्ञदान तपः कर्म नात्याज्यम इति चापरे निश्चयं शृणु मे तत्र त्यागे भरत सत्तमा त्यागो हि पुरुषा व्याघ्र त्रिविधा संप्रकीर्ता यज्ञदान तपः कर्म नात्याज्यम कारमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषाम् एतान्यपि तु कर्माणि संगम त्यक्त्वा फलानि च कर्तव्यानीति में पार्थ निश्चितं मतमुत्तमम् नीतसु संन्यास कर्मणो नोपपद्यते मोहात् तस्य परित्यागस्तामसा परिकीर्तिता दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सा कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नीतं कृते अर्जुन संगम त्यक्त्वा फलं चैव सा त्यागः सात्विको मतः नाद्वेष्ट कुशलम कर्म कुशले नानुषज्यते त्यागी सत्व समाविष्टो मेधावी छिन्न संशया नहि देवता शक्यम त्यक्तुम कर्माण्यशेषा यस्तु कर्म फल त्यागी सा त्यागित्यभिधीयते अनिष्टमिष्टम मिश्रम च त्रिविधम कर्मणा फलम भवत्यत्यागिनां प्रीत्या नातो संन्यासिनां कुचित् पंचैतानि महाबाहो कारणानि निबोध में सांख्ये कृतान्ते प्रोक्तानि सिद्धे सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पंचमम् शरीरवाङ् मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पंचैते तस्य हेतवः तत्रैवं सत्कर्तारम् आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वान् नासा पश्यति दुर्मतिः यस्य नाहंकृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् नाहन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म करतेति त्रिविधा कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिधैव गुण भेदिता प्रोच्यते गुण संख्याने यथावच्छृणुतान्यपि सर्वभूतेषु एनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्तेन तु यज्ज्ञानं नाना भावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृष्णवदे कस्मिन् कार्ये सक्तमहेतुकम् अतत्त्वात् वदल्पं च तत्तामसमुदाहृतम् नीतं संग्रहितम् अरागद्वेषताकृतम् अफलापेप्सुना कर्म यत्तत्सात्विकमुच्यते यत्तु कामेत्न कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तदराजसमुदाहृतम् अनुबंधं क्षयं हिंसाम् अनुपेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्त संघो अनहंवादी धृत्युत्साह समन्वितः सिद्ध सिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फल प्रेप्सु लुब्धो हिंसात्मको शुचिः हर्ष शोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः काम अयुक्तः प्राकृतः शब्दः शठो नैष्कृत कोलुषः विषादी दीर्घसूत्री च कर्ता तामसुच्यते बुद्धिर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्तेन धनंजय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भये बंधं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी यया धर्मम अधर्मं च कार्यं चाकर्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्मतिया मन्यते तमसा वृता सर्वार्थान् विपरीतान् च
बुद्धि सा पार्थ तामसी धृत्ताया धारयते मनः प्राणेन्द्रिय क्रिया योगेनाभ्यविचारिण्या धृति सा पार्थ सात्विकी या तु धर्म कामार्थान धृत्ता धारयते अर्जुना प्रसंगेन फलाकांक्षी धृति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं वदमेव च ना विमुञ्चतु दुर्मेधा धृति सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुखान्तं च निगच्छति यत्तदग्रे विषमो परिणामे अमृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम् विषेन्द्रिय संयोगात् यत्तदग्रे अमृतोपमं परिणामे विषमो तत्सुखं राजसं सुतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतं नातदस्य पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिर्मुक्तं यदेभिः स्यात्रिभिर्गुणैः ब्राह्मण क्षत्रिय विषां शूद्राणां च परं तप कर्माणि प्रविभक्तानि स्वभाव प्रभुवैर्गुणैः शमो दमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमासक्त्यं ब्रह्म कर्म स्वभावजम् शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वर भावश्च क्षात्रं कर्म स्वभावजम् कृषि गौरक्ष वाणिज्यं वैश्य कर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरता सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं जगत् स्वकर्मणा तमभ्यर्च सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मा सुनिष्ठितात् स्वभावनीतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरावृता असक्त बुद्धि सर्वत्र जितात्मा विगत स्पृहा नैष्कर्म सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परां बुद्ध्या विशुद्ध्या युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ विदुष्य च विविक्त सेवी लघ्वासी यदवाक्याय मानसा ध्यान योग परो नित्यं वैराग्यं समुपासितः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शांतो ब्रह्म भूयाय कल्पते ब्रह्मभूता प्रसन्नात्मा न शोचति न कांक्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्विपाश्रया मद्प्रसादादवाप्नोति शाश्वतं पदमभ्यं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धि ज्ञानं पाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मदप्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारान् न श्रोष्यसि विनङ्क्षसि यदहङ्कारमाश्रित्य नायोऽसीति मन्यसे मिथ्यैषा व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धा स्वेन कर्मणा कर्तुं नेच्छसि यन मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशोऽर्जुन तिष्ठति भ्राम्यन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इदं ते ज्ञानमाख्यातं गुह्याति गुह्यतरं मया ब्रह्मस्यै तदशेषेण यथेच्छसि तथा कुरु
सर्वगुह्यतमं भूयः शृणु मे परमं वचः। इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्। मनमना भव मदभक्तो मद्याजी मां नमस्कुरु। मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽभ्यसूयते। या इमं परमं गुह्यं मदभक्तेष्वभिधास्यते भक्तिं मयि परां कृत्वा मामेवै सत्य संशयः। न च तस्मान् मनुष्येषु कश्चिन् मे प्रियकृत्तमः भविता न च मे तस्माद् अन्यः प्रीतरो भुवि। अध्यक्षते च इमं धर्म्यं संवादमावयो ज्ञान यज्ञेन तेनाहम् इष्टः स्यामिति मे मतिः। श्रद्धावान् अनुसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम्। कच्चिदेतच्छ्रुतं पार्थ त्वैकाग्रेण चेतसा कच्चिदज्ञान सम्मोह प्रणष्टस्ते धनंजय। अर्जुन उवाच नष्टो मोह स्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युत। स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममशोषम् अद्भुतं रोमहर्षणं। व्यासप्रसादाच्छ्रुतवान् एतत् गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयेत स्वयं। राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः। तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्ष संन्यास योगो नाम अष्टादशोऽध्याय। हरे कृष्ण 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 हरे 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 राम राम राम